नमः श्री यतिराजाय विवेकानंद सूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिने। श्री गुरुभ्यो नमः। आदि शिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यंतां वंदे गुरु परंपरां। परमादरणीयान् पदवाक्य प्रमाण पारावारीन् अस्मद् गुरुचरणान् साष्टांगं प्रणिपत्य अस्माकं सर्वेषां पूज्यान् नितांत निर्मल स्वांतःकरणान् स्वामीचरणान् सश्रद्धं नमस्कृत्य उपस्थितान् विदुषश्च प्रणम्य अद्यतनं व्याख्यानं प्रारभ्यते। र प्रत्याहार विषये प्राचीन नवीन वैयाकरणयोर् मध्ये मतभेदः दृश्यते। तत्र कैयटमतानुयायिनां प्राचीनानां एवञ्च नागेशभट्टानां मतं अस्माभिः ह्यः परिशीलितं। तत्र ये अवशिष्टांशाः विचाराः वर्तन्ते तान् विचारान् यथामति यथाकालं अत्र प्रस्तौमि। प्राचीनैः उक्तमासीत् अतोलरांतस्य इति सूत्रघटक लकारोच्चारण सामर्थ्यात् र प्रत्याहारः अनित्यः। अनित्यत्वस्य पञ्चधा अभिप्रायः नव्यमतानुयायिभिः प्रकटितः एवञ्च आद्यत्रयाभिप्रायस्य खण्डनं कृतं। अवशिष्ट अभिप्रायद्वयस्य अनित्यत्वबोधनाय अतोलरांतस्य इति सूत्रे लकारोच्चारणं आवश्यकं न वर्तते इति प्राचीनैः नवीनैः प्रतिपादितम्। इतः अग्रे नव्यैः खण्डने कृते सति प्राचीनैः उच्यते यत् भवद्भिः स्वयमेव रप्रत्यहारो अनित्यः इति मदुक्तपक्षस्य पञ्चधा अभिप्रायाः वर्णिताः। रप्रत्यहारो अनित्यः
इति वाक्यस्य भवदुक्तेषु अभिप्रायेषु मम कश्चन अपि अभिप्रायः नास्ति। तर्हि नवीनाः पृच्छेयुः कः अभिप्रायः? तर्हि प्राचीनैः उच्यते यथा लोके कश्चन देवदत्तः वर्तते, सा देवदत्तः विष्णु रूपार्थ बोधनेच्छया हरिपदम् उच्चारयति, तदा देवदत्तोच्चरित हरिपद धर्मिक तात्पर्य ज्ञानेन देवदत्तत्वावच्छिन्न विषयक एव बोधो भवति, विष्णुत्वावच्छिन्न विषयक एव बोधो भवति। यदभिप्रायेण यः शब्दः उच्चरितः तेन उच्चरितेन शब्देन तदर्थ विषयक एव बोधः लोके दृश्यते। पश्यन्तु उत्तम महोदयः वर्तते, स उत्तम महोदयः विष्णुत्वावच्छिन्न रूपार्थ बोधनेच्छया हरिपदम् उच्चरितम्। तर्हि उत्तम महोदयैः उच्चरितेन हरिपदेन विष्णुत्वावच्छिन्न विषयक एव बोधः भविष्यति, न तु कपित्वावच्छिन्न विषयकः बोधः। एवमेव यज्ञदत्तोच्चरित हरिशब्देन इन्द्रत्वावच्छिन्न विषयक एव बोधः, यतो हि यदि यज्ञदत्तः इन्द्रत्वावच्छिन्न विषयक बोधजननेच्छया हरिपदम् उच्चरितं चेत् यज्ञदत्तोच्चरित हरिपद धार्मिक शक्ततावच्छेदक तात्पर्य ज्ञानम् इन्द्रत्वावच्छिन्न विषयकमेव धियं जनयति, न तु कपित्वावच्छिन्न विषयकम् अश्वत्वावच्छिन्न विषयकम् इति लोके दृश्यते। यदि एकेन तात्पर्य ज्ञानेन सर्वविषयक बोधः जन्येत तर्हि विष्णुं पूजय इत्यादौ भोजन रूप प्रकरण विशेषस्य सत्वेपि केनचित् पुरुष विशेषे विशेषेण उच्चरितात् हरिशब्दात् विष्णु शब्दात् वा भिन्न भिन्नार्थ विषयक शब्द बोधापत्ति स्यात्, किन्तु न तथा दृश्यते। विष्णु हरिम आनय हरिम पूजय हरिम पूजय इत्यादौ भोजन पूजन रूप प्रकरण सद्भावात् विष्णुत्वावच्छिन्न विषयक बोध एव न तु कपित्वावच्छिन्न विषयकः बोधः इति लोके बहुधा दृश्यते। तदवत् शास्त्रेपि दृश्यते। किम्? वृद्धिरादैच इति सूत्रं वृद्धिपदस्य आदैच रूपे अर्थे शक्तौ बोधितायां सत्यां सर्वत्र अष्टाध्यायीयां वृद्धिपदत्वावच्छेदेन आदैच विषयक बोध एव अनुभव सिद्धः, न तु अन्य विषयकः बोधः। एतादृशं अष्टाध्यायीयां किमपि सूत्रं न वर्तते यत्र सूत्रे वृद्धिपदं स्यात् तस्य अर्थः आदैच न स्यात्। वृद्धिरेचि वृद्धिर्यस्य चामादेस्तद् वृद्धं मृजेर्वृद्धिः इत्यादिषु सर्वेषु सूत्रेषु वृद्धिपदस्य आदैच रूप एव अर्थः,
तदभिन्नः अर्थः नास्ति तर्हि वृद्धिरादैच इति सूत्रेण वृद्धिपदस्य शक्तिबोधितायां सत्यां वृद्धिपदस्य यस्मिन् अर्थे शक्तिग्रहः जातः सर्वत्र अष्टाध्याय्यां वृद्धिपदत्वावच्छेदेन वृद्धिपदं तमर्थमेव बोधयति न तु भिन्नार्थं बोधयति अस्यां च स्थितौ आदिरन्त्येन सहेता इति सूत्रेण रप्रत्यहारस्य रेफलकारयोः उभयोः वर्णयोः शक्तिः बोधिता बोधितायाञ्च शक्तौ रेफपदवत्त्वावच्छेदेन रेफलकारविषयकः यः बोधः प्रसक्तः तस्मिन् बोधे प्रसक्ते सति अतोल्रान्तस्य इति सूत्रेण अतोल्रान्तस्य इति सूत्रे लकारोच्चारणसामर्थ्यात् तादृशबोधप्रयोजकतात्पर्यं संकोच्यते तात्पर्यं संकोच्यते तात्पर्यसंकोचः क्रियते यत् सर्वत्र अष्टाध्याय्यां रेफपदं रेफलकारोभयबोधक न अपितु उरनरपरः इति सूत्रघटकरेफपदं रेफलकारोभयबोधकं तदतिरिक्तसूत्रेषु रेफपदं रेफलकारोभयबोधकं न इति तात्पर्यसंकोचरूपमेव अनित्यत्वम् अस्माकम् अभिष्टम् अधुना तात्पर्यविशेषस्य संकोचस्तु अन्येन केनचित् प्रमाणेन न प्राप्तम् अतः तात्पर्यविशेषरूपसंकोचस्य अन्येन केनचित् प्रमाणेन अप्राप्तत्वात् तात्पर्यसंकोचार्थम् अतोल्रान्तस्य इति सूत्रे लकारोच्चारणस्य सार्थक्यं वर्तते पूर्वं किमासीत् पश्यन्तु नवीनैः उक्तं बोधो अनित्यः तात्पर्यम् अनित्यम् तर्हि लकारोच्चारणं विनापि बोधस्य तात्पर्यस्य अनित्यत्वं दर्शनान्तरीयसिद्धान्ते प्रतिपादितमस्ति तदर्थम् अतोल्रान्तस्य इति सूत्रे लकारोच्चारणस्य आवश्यकता नासीत् किन्तु अधुना तात्पर्यसंकोचः दर्शनान्तरीयसिद्धान्तरीत्यापि न प्राप्तः तर्हि अधुना तात्पर्य विशेष संकोचार्थम् उरणरपरः अतोल्रान्तस्य इति सूत्रे लकारोच्चारणम् आवश्यकं वर्तते अतः लकारोच्चारणस्य स्वांशे चारितार्थ्यम् आगतम् एवञ्च ज्ञापकं तदेव वरं यत् स्वांशे चरितार्थं वचनसिद्धि फलमन्यत् इति अभियुक्तवचनेन साकं न विरोधः इति प्राचीनाः स्वपक्षतः रप्रत्यहारो अनित्याः इत्यस्य वाक्यस्य तात्पर्यं प्रतिपादितवन्तः तदुपरि नवीनाः वदन्ति सत्यं रप्रत्यहारो अनित्यः इत्यस्य अर्थः भवद्भिः तात्पर्यसंकोचर् रूपं अनित्यत्वं स्वीकृतम् एतच्च एतादृशम् अनित्यत्वं यद्यपि केनचित् प्रमाणेन न प्राप्तम् अतः तादृशानित्यत्वबोधनाय अतोल्रान्तस्य इति सूत्रे लकारोच्चारणस्य स्वांशे चारितार्थ्यम् अवश्यं वक्तुं शक्यते किन्तु तस्य फलं प्रतिपादयितुं न शक्यते कथं तर्हि नवीनाः पृच्छन्ति
रप्रत्यहारा नित्यत्वस्य भवद्भि फलं किं प्रतिपादितं रसाभ्याम रोणः इत्यत्र रेफपदेन रेफलकारयोः उभयोः ग्रहणं न स्यात् रदाभ्याम निष्ठातो नः पूर्वस्य चतः इति सूत्रेण रेफलकारयोः उभयोः ग्रहणं न स्यात् ये इदमेव फलं प्रतिपादितं खलु उत्तम जी आम आम तत् फलं भवितुं न आम एवं कमलानाम इत्यादि स्वपि तथा सत्यम सत्यम कमलानाम इत्यादि यदा रसाभ्याम सूत्र घटक रेफ पदेन रेफ लकारयोः उभयोः ग्रहणं स्यात् तथा सति कमलानाम इत्यत्र अणत्वापत्तिः रदाभ्याम इत्यत्र रेफ पदेन रेफ लकारयोः उभयोः ग्रहणं स्यात् तथा सति प्रफुल्तम इत्यत्र अणत्वापत्तिश्च स्यात् एवं वनस्य रात्सस्य सत्यं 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 किन्तु किन्तु अधुना प्राचीनाः वदन्ति सावधानतया श्रोतव्यं रसाभ्यां रोणः समानपदे इत्यत्र शकारः वर्णः अस्ति न वा अस्ति तर्हि एका परिभाषा वर्तते सहचरिता सहचरितयोः सहचरितस्यैव ग्रहणम् अतः सहचरिता सहचरितयोः सहचरितस्यैव ग्रहणम् इत्यनया परिभाषया रसाभ्यां रोणः समानपदे इति सूत्रघटकशकाररूपवर्णसाहचर्येण रेफोऽपि वर्ण एव ग्रहिष्यते अतः रेफेन प्रत्यहारस्य ग्रहणमेव न प्राप्तं येन रेफपदेन रेफलकारयोः उभयोः बोधस्य अतः अनित्यत्वकल्पनं विनापि साहचर्यपरिभाषाश्रयणेनैव रसाभ्यां रोणः समानपदे इति सूत्रघटकरेफपदेन वर्ण एव ग्रहिष्यते न तु प्रत्यहारः एवमेव रदाभ्यां निष्ठातो नः पूर्वस्य चतः इत्यत्र दकाररूपवर्णसाहचर्येण रेफोऽपि वर्ण एव ग्रहिष्यते अतः रप्रत्यहारानित्यत्वं विनापि रेफपदेन वर्णमात्रस्यैव ग्रहणं प्राप्तं न तु रेफलकारोभयोः वर्णयोः अतः रेफलकारोभयविषयकबोधवारणाय रप्रत्यहारानित्यत्वकल्पनं न युक्तम् इति नवीनाः वदन्ति वनुरच रात्सस्य इत्यादिषु कथं वनुरच इत्यत्र तु आमां शृण्वन्तु नावश्यकं तदुपरि प्राचीनाः वदन्ति सत्यं साहचर्यपरिभाषा यदि पूर्वोक्तसूत्रद्वयोः प्रवर्त्येत तदा भवद्भिः एवं वक्तुं शक्यते किन्तु अत्र साहचर्यपरिभाषा प्रवृत्तिः वक्तुं न शक्यते कुतः तर्हि द्वि स्त्री चतुरिति कृत्वार्थे इति सूत्रं वर्तते अस्मिन् सूत्रे कृत्वार्थग्रहणेन सहचरिता सहचरितयोः सहचरितस्यैव ग्रहणम् अस्याः परिभाषायाः अनित्यत्वं ज्ञाप्यते अतः परिभाषायाः अनित्यत्वात् रसाभ्यां रदाभ्याम् इत्यनयोः सूत्रयोः प्रवृत्तिः न स्यात् एवञ्च रेफपदेन रेफलकारयोः उभयोः ग्रहणं प्रसक्तं तद्वारणाय रप्रत्यहारानित्यत्वम् आवश्यमेव कल्पनीयम् किञ्च यत्र साहचर्यम् आश्रयितुं न शक्यते
बनोरच रात्सस्य इत्यादौ तत्र रेफपदेन रोरि इत्यादौ तत्र रेफपदेन रेफलकारयोः उभयोः ग्रहणं प्राप्तमेव साहचर्य परिभाषायाः अनित्यत्व नित्यत्व स्वीकार पक्षेपि यतो हि अनित्यत्वम् इत्यस्य इष्टस्थले प्रवृत्तिः अनिष्टस्थले अप्रवृत्तिः तरी रदाभ्याम रसाभ्याम इति इष्टस्थलमेव वर्तते अतः अत्र साहचर्य परिभाषा प्रवर्तयिष्यते तरी प्राचीनाः वदन्ति यत्र अन्यः कश्चन वर्ण एव नास्ति तत्र तु साहचर्य परिभाषा श्रयणेनापि वर्ण रूपः रेफः ग्रहीतुं न शक्यते अतः तत्र रेफलकारयोः उभयोः बोधः प्राप्तः तन्निवारणार्थं रप्रत्यहारानित्यत्वं कल्पनीयम् तदुपरि नवीनाः वदन्ति यत् सत्यम् अधुना साहचर्य परिभाषा नित्या भवतु अनित्या वा वनोरच रात्सस्य इत्यादौ वर्णान्तरस्य ग्रहणं नास्ति तदापि रेफपदेन रेफलकारयोः उभयोः बोधः वक्तुं न शक्यते कथं तर्हि उच्यते यत् रे अणपदेन सर्वत्र अणप्रत्यहार एव गृह्यते वा अणपदेन अणपदेन अणप्रत्यहारः अस्ति न वा आम् अस्ति तर्हि यत्र यत्र अष्टाध्याय्याम् अणः ग्रहणं तत्र सर्वत्रापि अणपदेन अणप्रत्यहारः गृह्यते न न प्रत्ययस्यापि क्वचित् ग्रहणमस्ति हा कर्मण्यण इत्यत्र अणप्रत्यय तस्यापत्यम् अणप्रत्ययस्य अस्ति तदर्थं आमाम् तदर्थं अणप्रत्यहारस्य अनित्यत्वं न कल्प्यते खलु आम् अणप्रत्यहारस्य नित्यत्वेपि क्वचित् अणपदेन अकारादिणान्तसमुदायघटकवर्णस्य क्वचिच्च अणपदेन अणप्रत्ययस्य बोधः भवति यत्र प्रत्ययाधिकारे अणशब्दः पठितः तत्र अणशब्देन प्रत्ययस्यैव बोधः प्रत्ययाधिकार बहिर्भूतेन अणशब्देन अकारादिणान्त समुदाय घटक वर्णस्य बोधः इति अस्माभिः स्वीक्रियते एव एकत्र अणशब्देन अकारादिणान्त समुदाय घटक वर्णस्य अपरत्र अणशब्देन प्रत्ययस्य ग्रहणाय अणप्रत्यहारस्य अनित्यत्वं नैव कल्प्यते तदवत् रेफपदेन उरनरपरः इति सूत्रे रेफलकारयोः ग्रहणं वनोरच रात्सस्य इत्यादौ रेफपदेन र इति एकस्यैव वर्णस्य ग्रहणं भविष्यति तदर्थं रप्रत्यहारानित्यत्वस्य आश्रयणं न करणीयम् तर्हि प्राचीनाः पृच्छेयुः यत् अणशब्देन एकत्र अकारादिणान्तसमुदायघटकवर्णस्य अपरत्र अणप्रत्ययस्य बोधः भवति तत्र तु भवद्भिः स्वयमेव हेतुः उक्तः यत्र प्रत्ययाधिकारे अण इत्यस्य पाठः वर्तते तत्र अणशब्देन प्रत्यय एव गृह्यते यत्र तु प्रत्ययाधिकारे अणशब्दः न पठितः अणुदित्सवर्णस्य अणोप्रगृह्यस्यानुनासिकः ढ्रलोपे पूर्वस्य दीर्घोणः इत्यादि सूत्रेषु
तत्र अनशब्देन अकारादिणान्त समुदाय घटक वर्णस्य ग्रहणं भवति। अत्र किं विनिगम तत्र तु प्रत्ययाधिकार पठितत्वं प्रत्ययाधिकार पठितत्वाभावः इमौ द्वौ हेतुस्तः अतः तत्र तथा वक्तुं शक्यते। अत्र कथं वक्तुं शक्यते तर्हि उच्यते नवीनाः वदन्ति यत् रसाभ्याम ऋणः समान पदे इत्यत्र रेफ पदेन रेफ मात्रस्यैव ग्रहणम् कथम् तत्र र इति प्रत्याहार एव नास्ति कुतो न प्रत्याहारः तर्हि उच्यते रेफोत्तर वर्ति अकारः न इत्संज्ञकः रेफोत्तरवर्ति अकारः इत्संज्ञकः नास्ति अतः आदिरन्तेन सहेता इति सूत्रस्य अर्थः भवद्भिः पूर्वं पठित एव तर्हि अधुना अन्त्य इत सादृश्यं रसाभ्यां सूत्रघटक रेफोत्तरवर्ति अकारे वक्तुमेव न शक्यते यतो हि तत्र सादृश्यं अन्त इत सादृश्यं इत्संज्ञकत्वा इत्संज्ञकत्व समानाधिकरण अत्वरूपेण वक्तव्यम् एवञ्च इत्संज्ञकत्वमपि अपेक्षते अत्वमपि अपेक्षते एवञ्च लणसूत्रघटक अकारसादृश्यं रसाभ्यां सूत्रघटक रेफोत्तरवर्ति अकारे इत्संज्ञकत्व समानाधिकरण अत्वधर्मेण वक्तव्यम् अत्र अत्वधर्मस्य सत्वेपि इत्संज्ञकत्वं रेफोत्तरवर्ति अकारे नास्ति तस्य उच्चारणार्थकत्वात् अतः रेफोत्तरवर्ति अकारस्य अनुनासिकत्वाभावेन इत्संज्ञकत्वाभावात् र इति प्रत्यहारस्य ग्रहणं न भविष्यति तर्हि उच्यते अत्र रेफोत्तरवर्ति अकारः रसाभ्याम् इति सूत्रे रेफोत्तरवर्ति अकारः इत्संज्ञकः नास्ति इति कुतः भवद्भिः अवगतम् तर्हि उच्यते शकारः श इत्यत्र अकारः उच्चारणार्थकः अस्ति अथवा अकारः इत्संज्ञकः अस्ति उत्तम जी आम शकारोत्तरवर्ती अकारः उच्चारणार्थकः वर्तते इत्संज्ञको वा उच्चारणार्थकः तर्हि तर्हि अत्र रेफोत्तरवर्ती अकारोपि उच्चारणार्थक एव अस्ति इत्संज्ञक एव नास्ति अतः र इति प्रत्याहाराश्रयणं कर्तुम् अत्र सूत्रे न शक्यते अत्र सूत्रे इत्युक्ते रसाभ्याम् इति सूत्रे न शक्यते एवमेव रदाभ्याम् अत्र दकारोत्तरवर्ति अकारः इत्संज्ञकः न अपि तु उच्चारणार्थक एव एवञ्च रेफोत्तरवर्ति अकार अपि न इत्संज्ञकः अपि तु उच्चारणार्थक एव वर्तते शकारे अकारः उच्चारणार्थक इति कृत्वा अत्र रकारे अपि तथा भविष्यति इति कथं वक्तुं शक्यते अधुना सूत्रकारस्य तथा शैली एकत्र इत्संज्ञकत्वम् अपरत्र उच्चारणार्थकत्वं किमर्थं सूत्रकारैः क्रियात् तर्हि तु पुनः सहचरितविधिरेव आगच्छति यतोहि तत्र अकारः उच्चारणार्थकः अस्ति अधुना साहचर्यपरिभाषायाः आश्रयणं विनापि एतद् वक्तुं शक्यते उच्चारणार्थकत्वम् अस्ति न वा आम् अकारोत्तरवर्ति अकारस्य उच्चारणार्थकत्वम् अस्ति न वा अस्ति अस्ति तर्हि रेफोत्तरवर्ति अकारस्य एव उच्चारणार्थकत्वमेव यदि अस्य इत्संज्ञकत्वम् अस्ति तर्हि तत्रापि इत्संज्ञकत्वं वक्तव्यम् रदाभ्याम् इत्यत्रापि एवमेव रात्सस्य इत्यत्रापि एवमेव अकारः इत्संज्ञकः नास्ति इत्संज्ञकत्वस्वीकारे तस्य किं प्रयोजनम्
रात्सस्य इत्यत्र रेफोत्रवर्ती यः अकारः स इत्संज्ञकः अस्ति तर्हि तस्य किं प्रयोजनम् प्रयोजनं नास्ति केवलं एतद् एवमेव प्रयोजनं प्रतिपादनीयं यत् इत्संज्ञकः अस्ति अतः इत्संज्ञक इत्संज्ञक अकारस्य सत्वात् रात्सस्य इत्यत्र रेफपदेन रेफलकारयोः उभयोः बोधः प्रसक्तः दोषः आगतः तद्वारणाय रप्रत्यहारो अनित्यः इति तु नोचितम् उच्चारणार्थकत्वपक्षे दोषाः नागच्छन्ति बहुत्र उच्चारणार्थकवर्णानां सन्निवेशः सूत्रकारशैलीदृष्टः तर्हि तस्य इत्संज्ञकत्वं स्वीकृत्य दोषः आपादनीयः तद्दोषवारणाय रप्रत्यहाराश्रयणं करणीयम् इति तु सम्यक् नास्ति प्रक्षालनाधिपङ्कस्य दूरादस्पर्शनं वरम् अधुना शरीरे पङ्कं विलेप्य तस्य महर्गं फेनिलं किम् आगच्छति महंगा वाला साबुन कौन है नंबर वन लाइफ बॉय डेटॉल हाँ लाइफ बॉय द्वारा प्रक्षालनीय सम्यक अस्ति नास्ति महोदय तरी अधुना रात्सस्य इत्यत्र रेफोत्रवर्ती अकारः अनुनासिकः इति प्रतिज्ञाय तस्य इत्संज्ञां विधाय रेफपदेन रेफलकारयोः उभयोः ग्रहणं प्राप्तम् अयं दोषः तस्य परिहाराय रप्रत्यहारानित्यत्वं कल्पनीयम् इति तु न सम्यक् तदपेक्षया अकारः उच्चारणार्थक एव अस्ति यतो हि बहुत्र तथा उच्चारणार्थकत्वं दृष्टम् अतः लस्य इत्यादौ लकारोत्तरवर्ती अकारः उच्चारणार्थकः अस्ति न वा लट् इत्यत्र अकारः लट् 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 प्रत्यये अकारः उच्चारणार्थकः अस्ति न वा तर्हि अत्रापि उच्चारणार्थकत्वं स्वीक्रियतां तेन रप्रत्यहारस्य ग्रहणमेव न प्राप्तम् अतः तद्दोषवारणाय रप्रत्यहारानित्यत्वं नैव कल्पनीयम् इति नवीनाः अवोचन् तदुपरि प्राचीनैः उच्यते अयो भवतामेव सिद्धान्तः उच्चारणार्थकानां वर्णानामपि इत्संज्ञा लोपाभ्यामेव व्यावृत्तिः नागेशसिद्धान्तः अस्ति न वा आमाम् उच्चारणार्थकानामपि वर्णानाम् इत्संज्ञा लोपाभ्यामेव व्यावृत्तिः निवृत्तिः इति अस्ति नागेशसिद्धान्तः तर्हि अधुना सर्वेषाम् उच्चारणार्थकानां वर्णानाम् इत्संज्ञा लोपाभ्यामेव निवृत्तिः वक्तव्या भवति तर्हि अधुना रसाभ्याम् इति सूत्रे रेफोत्तरवर्ति अकारस्य इत्संज्ञकत्वे उच्चारणार्थकत्वेपि तस्य इत्संज्ञा लोपाभ्यामेव निवृत्तिः वक्तव्या तर्हि उच्चारणार्थकत्वपक्षेपि अनुनासिकत्वप्रतिज्ञा भवद्भिः नव्यैरपि कर्तव्या एव अवगतम् आमाम् आम् तर्हि अधुना तु रप्रत्यहार रेफपदेन रप्रत्यहारः आश्रयितुं शक्यते लणसूत्रघटक अकारसादृश्यम् इत्संज्ञकत्वविशिष्ट इत्संज्ञकत्वसमानाधिकरण अत्वरूपधर्मेण लणसूत्रघटक अकारसादृश्यम् अत्र नेतुं शक्यते अतः प्रत्यहाराश्रयणं प्राप्तम् तदुपरि शेखरग्रन्थे किञ्च इति पक्षः आगतः किञ्च इत्युक्ते किञ्च इत्यस्य अस्वारस्यं पूर्वम् अतोल्रान्तस्य इति सूत्रे लकारोच्चारणस्य वैयर्थ्यं स्यात् किञ्च लणसूत्रघटक अकारस्य अनुनासिकत्वस्वीकारे बहुषु यणपदघटितेषु अर्धमात्रा लाघवानुरोधेन यकारेणैव व्यवहरे अयम् अभिप्रायः यत् प्राचीनाः एवम् उक्तवन्तः यत्
उच्चारणार्थकानाम् अपि वर्णानाम् इति संज्ञा लोपाभ्याम् एव व्यावृत्तिः इति भवतां सिद्धान्तः। तर्हि अधुना रेफोत्तरवर्ति अकारस्य उच्चारणार्थकत्वं वक्तव्यं चेत् तस्य इत्संज्ञां कृत्वा लोपेनैव निवृत्तिः वक्तव्या। तर्हि अधुना अनुनासिकत्व प्रतिज्ञां विना इत्संज्ञा भवितुं नार्हति, यतो हि अचः इत्संज्ञा विधानाय उपदेशे जनुनासिक इति सूत्रम् एव प्रवर्तते। अतः अनुनासिकत्वं नूनं प्रतिज्ञातव्यम्। तर्हि तदुपरि प्राचीनाः किं वदन्ति, नवीनाः किं वदन्ति, यत् विधेयगत उच्चारणार्थकवर्णानाम् इत्संज्ञा लोपाभ्यां निवृत्तिः अस्माभिः उच्यते। अत्र रताभ्यां रसाभ्यां रात्सस्य इत्यादौ विधेयगतः उच्चारणार्थकः अकारः नास्ति, स तु निमित्तकुक्षौ प्रविष्टः। रसाभ्याम् इत्यत्र विधेयस्तु णकारः वर्तते, रदाभ्याम् इत्यत्र विधेयस्तु नकारः अस्ति, अतः निमित्तकुक्षौ उच्चारणार्थकः वर्णः प्रविष्टः। अस्माभिः किमुच्यते, विधेयगतस्य उच्चारणार्थकवर्णस्य इत्संज्ञालोपाभ्यां व्यावृत्तिः। तत्र अत्र विधेयगतः उच्चारणार्थकः अकारः भवति उत्तमजी? न भवति, न भवति, तस्य तु विधानं न, अतः तस्य विधानं नास्ति, अतः अस्मत्पक्षे न दोषः। तदुपरि झटति बहु जल्दी। प्राचीनाः वदन्ति बनोरच इति सूत्रमस्ति। बनोरच इत्यत्र बन्नन्तात् प्रातिपदिकात् ऋण्यभ्यो ङीप् इति सूत्रेणैव ङीप् प्रत्ययः सिद्धः। अतः ङीप् प्रत्ययस्य अनुवादकः इदम् अयं विधिः भवति। केवलं रान्तादेशे एव विधेयता भवति। तर्हि बनोरच इति सूत्रे रेफः विधेयः अस्ति न वा? आमां, तत्र विधेयता अस्ति। एवञ्च बनोरच, अत्र रेफोत्तरवर्ती अकारः उच्चारणार्थकः, स विधेयगतः उच्चारणार्थकः अकारः भवति न वा? आम्। तर्हि तस्य अधुना इत्संज्ञालोपाभ्याम् एव निवृत्तिः वक्तव्या? आम्, तर्हि तु पुनः रप्रत्ययस्य आशङ्का आश्रयणम् आगतम्। तर्हि तद् अधुना तत्र रेफपदेन रेफलकारयोः उभयोः बोधो मा भूत्, एतदर्थं रप्रत्यहारस्य अनित्यत्वं कल्पनीयम्। इत्यरुचेराः किञ्च बहुषु यणपदघटितेषु इति शेखरपङ्क्ति आगता। अधुना अनित्यत्वकल्पनस्य फलम् आगतं वनोरच इत्यत्र रेफपदेन रेफलकारयोः उभयोः ग्रहणं न स्यात्। एतदर्थम् अत्र रप्रत्यहारानित्यत्वं कल्पनीयम्। यत्र नागेशमते किञ्च इति शब्दः आगच्छति, तत्र पूर्व प्रतिपादितविषये अस्वारस्यं भवति। भवतां पार्श्वे पुस्तकम् अस्ति उत्तमजी? पठन्तु एकवारम्, एकवारं पठन्तु। पश्यतु, अहं तु तत् शृण्वन् एव अस्मि, तत्र कुत्र भवतां पाठम् एव शृणोमि, तत्र पुस्तकं तु न पश्यामि। ओहो, पुस्तकमपि द्रष्टव्यम्। तर्हि किञ्च इति ग्रन्थः अयं प्रथम किञ्च इति ग्रन्थः, किञ्च बहुषु यणपदघटितेषु सूत्रेषु अर्धमात्रा लाघवेन य प्रत्यहारेणैव व्यवहरेत्। अतोल्रान्तस्य इति सूत्रे लकार, पठामि, पठन्तु पठन्तु। किञ्च अनुबन्धानाम् अच् प्रत्यहारे ग्रहणाभावे आचारादप्रधानत्वात्
इति आगतम ततः पूर्वं ततः पूर्वं ततः पूर्वं परेतु हां परेतु अस्य अनुनासिकत्वे अत लान्तस्य इति सूत्रे पाणिनि लकारं नोच्चारयेत् प्रत्याहारेणैव निर्वाहात् किञ्च अस्य इति शून्यकत्वे बहुषु यन्पद घटित सूत्रेषु सूत्रे भाई हम सुनो एक जो थम किंच आया उससे पहले वाला पक्ष क्या था कि अतोल द्रांतस्य इति सूत्रे लकारम नोच्चारये प्रत्याहारे नैव व्यवहारे ये किंच से पहले वाला पक्ष आया हम तथा दृश्यते पुस्तके दृश्यताम तरी प्रथम पक्षे अतो शब्दांतरम दृश्यते हाँ सर्वैः म्यूट कर्तव्यम् अतो द्रांतस्य इति सूत्रे लकारोच्चारणस्य वैयर्थ्यं पूर्वं प्रतिपादितं तदुपरि नवीनैः प्राचीनैः उक्तं यत् अतोल्रान्तस्य इति सूत्रघटकलकारोच्चारणेन रप्रत्यहारस्य अनित्यत्वं कल्पयिष्यते बहुधा नव्यैः यतितं यत् अनित्यत्वस्य फलं नास्ति अन्तो गत्वा वनोरच इत्यत्र अनित्यत्वफलं प्राचीनैः प्रतिपादितम् एवं खलु आम् तरी अधुना रप्रत्यहारानित्यत्वबोधनाय अतोल्रान्तस्य इति सूत्रे लकारोच्चारणम् आवश्यकं वर्तते इति अरुचिं मनसि निधाय किञ्च अयं ग्रन्थः आगतः अधुना किञ्च इत्यतः पठन्तु किञ्च अस्य इत्संगकत्वे बहुषु यण्पदघटितसूत्रेषु अर्धमात्रा लाघवानुरोधेन या प्रत्याहारेणैव व्यवहरेत् हा किञ्च अस्य इत्संज्ञकत्वे अस्य इत्युक्ते लणसूत्रघटक अकारस्य इत्संज्ञकत्वे बहुषु यणपदघटितेषु सूत्रेषु अर्धमात्रा लाघवानुरोधेन या प्रत्याहारेणैव व्यवहरेत् अधुना लणसूत्रघटक अकारः यदि इत्संज्ञकः अस्ति तर्हि यण प्रत्यहारः लणसूत्रघटगणकारेण भवति अधुना लणसूत्रघटगणकारेण साध्याः सर्वेपि प्रत्यहाराः लणसूत्रघटक अकारेणैव भवन्तु एवञ्च यण प्रत्यहारस्य स्थाने या प्रत्यहारः भवतु एवञ्च यत्र यत्र प्रत्यहारेषु यणः ग्रहणं वर्तते तत्र सर्वत्रापि या प्रत्यहारेण व्यवह्रियते चेत् अर्धमात्रायाः लाघवं भवति भवति न वा आम् आम् भवति तर्हि अर्धमात्रा लाघवानुरोधेन या प्रत्यहारेणैव व्यवहरेत् किन्तु भगवता पाणिनिना तथा व्यवहारः न कृतो वर्तते तेन ज्ञायते लणसूत्रस्थः अकारः इत्संज्ञकः नास्ति अधुना भवतां प्रश्नः स्यात् बहुषु यणपदघटितेषु सूत्रेषु अर्धमात्रा लाघवानुरोधेन य प्रत्यहारेण व्यवहरेत् अत्र बहुषु यणपदघटितेषु सूत्रेषु यदि णकारोच्चारणं न कर्तव्यं भवति य प्रत्यहारेणैव व्यवहर्तव्यं तर्हि अर्धमात्रायाः लाघवं भवति अनेकमात्रायाः वा अर्धमात्रायाः लाघवं भवति पञ्च यणपदघटितानि पञ्च सूत्राणि सन्ति आमाम् आहत्य आहत्य तु तथा भवति प्रतिस्थलं अर्धमात्रायाः लाघवं न न तर्हि अर्धमात्रायाः लाघवं न वर्तते बहुषु यणपदघटितेषु सूत्रेषु अनेकम्
अनेक मात्रा लाघवानुरोधेन यह प्रत्याहारेण व्यवहरेत एवं पंक्ति ही लेख्य आसीत किंतु तथा न लिखतम तरी उच्यते अत्र एवं योजना कर्तव्या पंक्तेः बहुषु बहुषु अर्धमात्रा लाघवानुरोधेन किंच अस्य इत्संज्ञकत्वे अर्धमात्रा लाघवानुरोधेन बहुषु यण पद घटितेषु सूत्रेषु य प्रत्याहारेण व्यवहारे एवं किंच अस्य इत्संज्ञकत्वे अर्धमात्रा लाघवानुरोधेन बहुषु यण पद घटितेषु सूत्रेषु य प्रत्याहारेण व्यवहारे तर्हि यत्र यण प्रत्याहारस्य स्थाने य प्रत्याहार क्रियते चेत् अर्धमात्रायाः लाघवं भवति किन्तु भगवता पाणिनिना तथा न कृतं येन ज्ञायते यत् लणसूत्रस्थः आकारः इत्संज्ञकः नास्ति तदुपरि प्राचीनाः वदन्ति यत् विसर्ग पदस्य विसर्ग बिन्दुद्वये शक्तिः विसर्जनीय पदस्यापि बिन्दुद्वये शक्तिः एवञ्च विसर्जनीयस्य सह इति सूत्रे विसर्गस्य सह इत्येव उच्यमाने यत् विसर्जनीय इति पदस्य निवेशः भगवता पाणिनिना कृतः तेन ज्ञायते पर्यायवाचक शब्दानां लाघव गौरव चर्चा नाद्रियते अधुना यण प्रत्याहारो भवतु य प्रत्याहारो वा तर्हि अधुना यण प्रत्याहार य प्रत्याहारः इत्यनयोः पर्यायता भवति न वा आम् तर्हि विसर्जनीयस्य सह इति सूत्रे विसर्जनीय पदोपादानेन पर्यायवाचक शब्दानां लाघव गौरव चर्चा नाद्रियते इति ज्ञाप्यते एवञ्च यणोः प्रत्याहारयोः पर्यायत्वात् य प्रत्याहारस्य ग्रहणे यण प्रत्याहारस्य वा ग्रहणे मात्राकृत लाघव गौरव चर्चा नैव वर्तते किञ्च भाष्येऽपि सर्वेषां संज्ञाशब्दानां अर्धमात्रिकत्वं सर्वेऽपि संज्ञाबोधका संज्ञाशब्दाः अर्धमात्रिका एव वर्तन्ते तर्हि अधुना भाष्य प्रामाण्यात् यण इत्यस्यापि अर्धमात्रिकत्वं य इत्यस्यापि अर्धमात्रिकत्वम् अतः अयमपि दोषः नागेशभट्टैः भवद्भिः दातुं न शक्यते अवगतम् आमाम् इति अरुचिं मनसि निधाय द्वितीयः किञ्च ग्रन्थः आगच्छति किञ्च प्रत्याहारेषु अनुबन्धानां अजग्रहणेषु ग्रहणं न प्रत्याहारेषु अनुबन्धानां प्रत्याहारेषु ग्रहणाभावाय भगवता भाष्यकृता त्रयः हेतवः प्रदर्शिताः आचारात् अप्रधानत्वात् लोपश्च बलवत्तरः इति तत्र लणसूत्रस्थावर्णस्य अनुनासिकत्वस्वीकारे भाष्योक्तस्य तृतीयस्य हेतोः अव्यापकत्वापत्तिरूपः दोषः भवति कथम् तर्हि उच्यते यत् प्रत्याहारेषु अनुबन्धानां ग्रहणं न भवति इत्युक्ते प्रत्याहाराः अनुबन्धाः प्रत्याहारजन्यबोधविषयत्वाभाववन्तः हेतुः कः तर्हि भाष्यकारैः त्रयः हेतवः प्रदर्शिताः आचारात् अप्रधानत्वात् लोपश्च बलवत्तरः आचारात् इत्युक्ते भगवतः पाणिनेः शब्दप्रयोगरूपव्यवहारात् अनुबन्धानां प्रत्याहारेषु ग्रहणं न भवति यदि ग्रहणं स्यात् तर्हि अनुनासिक इत्यादौ यणादेशापत्ति स्यात् अतः यणादेशः न कृतः यलोपो वा न कृतः तेन ज्ञायते यत् अनुबन्धानां प्रत्याहारेषु ग्रहणं न भवति आचारात् अप्रधानत्वात् प्राधान्यं नाम प्रत्याहारेषु
प्रधानानां वर्णानामेव ग्रहणं भवति प्राधान्यं च श्रुति घटकत्वं प्रधानत्वं श्रुत्य घटकत्वं अप्रधानत्वं तर्हि वर्णसमाम्नायेषु अस्माभिः अधिगतं खलु अनुबन्धातिरिक्ताः सर्वेऽपि वर्णाः श्रुति घटकाः वर्तन्ते अनुबन्धस्तु न श्रुति घटकः अनुबन्धस्तु महेश्वरकृतः एवञ्च श्रुति घटकत्वरूप प्राधान्यम् अकारादिषु वर्णेषु अस्ति अप्राधान्यं वर्तते अनुबन्धे एवञ्च प्रधानाप्रधानयोः प्रधाने कार्ये सम्प्रत्ययः इत्यनया परिभाषया आदिरन्तेन सहेता इति सूत्रेण प्रत्यहारस्य शक्तिग्रहकाले प्रधानेषु एव शक्ति गृह्यते अप्रधानेषु श्रुति अघटितेषु श्रुति अघटकेषु अनुबन्धेषु शक्ति न गृह्यते अतः अनुबन्धानां प्रत्यहारेषु ग्रहणं नास्ति इदं हेतुद्वयं भवन्तः जानन्ति अतः शीघ्रतया मया प्रतिपादितम् तृतीयः हेतुः वर्तते लोपश्च बलवत्तरः अत्र चकारः हेतु बोधकः एवञ्च लोपः इत्यस्य अर्थः लोपात् लोपात् इत्युक्ते तस्य लोपः इति शास्त्रात् तस्य लोपः इति शास्त्रात् इत्यस्य अर्थः लोपशास्त्रीयोद्देश्यतावच्छेदकाक्रान्तत्वात् एवञ्च अधुना अनुमानप्रयोगः प्राप्तः अनुबन्धाः प्रत्यहारजन्यबोधविषयत्वाभाववन्तः लोपशास्त्रीयोद्देश्यतावच्छेदकाक्रान्तत्वात् एवञ्च अयं यः भाष्योक्तः तृतीयः हेतुः वर्तते अस्य हेतोः अव्यापकत्वापत्तिः स्यात् तर्हि अधुना हेतोः अव्यापकत्वं गुण एव न तु दोषः इति प्रश्नः भवति पर्वतो वह्निमान् धूमात् इत्यत्र धूमरूपः हेतुः अव्यापकः वर्तते अत एव धूमरूपहेतुना वह्नेः पर्वते अनुमितिर्भवति यत्र तु हेतुः व्यापकः भवति धूमवान् वह्नेः तर्हि स हेतुः व्यभिचारी भवति एवञ्च व्यभिचारी वह्नी हेतुना पर्वते धूमानुमितिः न भवति तर्हि हेतोः अव्यापकत्वं गुण एव न तु दोषः तर्हि किमर्थं भाष्योक्तस्य तृतीयहेतोः अव्यापकत्वापत्तिरूपः दोषः भवद्भिः प्रतिपाद्यते तर्हि नागेशभट्टानाम् आशयः अनुमितिः द्विविधा पक्षतावच्छेदकसामानाधिकरण्येन अनुमितिः पक्षतावच्छेदकावच्छेदेन च अनुमितिः तत्र पक्षतावच्छेदकसामानाधिकरण्येन अनुमितिः इत्यस्य अर्थः विधये यदि पक्षतावच्छेदकसामानाधिकरण्यसंसर्गः भासते तर्हि सा अनुमितिः पक्षतावच्छेदकसामानाधिकरण्येन अनुमितिः भवति यदि विधये पक्षतावच्छेदकव्यापकत्वं भासते तदा सा अनुमितिः पक्षतावच्छेदकावच्छेदेन अनुमितिः भवति पश्यन्तु पर्वतो वह्निमान् धूमात् अत्र पर्वतत्वव्यापकत्वं वह्नौ न भासते पर्वतत्वावच्छेदेन पर्वते वह्निमत्ता ज्ञानं न अपेक्षते अपि तु यस्मिन् पर्वते भूमः दृश्यते तस्मिन्नेव पर्वते वह्निसाधनाय पर्वतो वह्निमान् धूमात् इत्यनुमितिः क्रियते एवञ्च पर्वतो वह्निमान् धूमात् इयम् अनुमितिः पक्षतावच्छेदकसामानाधिकरण्येन अनुमितिः वर्तते यत्र तु सर्वेष्वपि पक्षेषु साद्धवत्तानिश्चयाय अनुमितिः क्रियते सा अनुमितिः पक्षतावच्छेदकावच्छेदेन अनुमितिः भवति यथा घटः अनित्यः कार्यत्वात् अत्र अनित्यत्वरूपं साध्यं सर्वेषु घटेषु बोधनीयम् अस्ति अथवा कस्मिंश्चित् एकस्मिन् घटे उत्तम जी सर्वस्मिन् घटे एवञ्च अत्र यत्र यत्र घटत्वं तत्र तत्र अनित्यत्वं चिकीर्षितमस्ति न वा आम्
तरी अत्र पक्षतावच्छेदकं भवति घटत्वं तद्व्यापकत्वं अनित्यत्वे अभिप्रेतं अतः घटो अनित्यः कार्यत्वात् इयम् अनुमितिः पक्षतावच्छेदकावच्छेदेन इयम् अनुमितिः इयम् अनुमितिः एवञ्च अधुना सर्वेषु अनुबन्धेषु प्रत्याहार जन्य बोध विषयत्वा भावः अपेक्षितः एवं नास्ति यत् एकस्मिन् अनुबन्धे एकस्य अनुबन्धस्य प्रत्याहारेषु ग्रहणं नास्ति अपरस्य अनुबन्धस्य प्रत्याहारेषु ग्रहणम् अस्ति एवं तु नास्ति यथा अ इ उण सूत्र घट गणकारस्य अच् प्रत्याहारेण ग्रहणं तद्वत् रिल् रिक् इति सूत्र घटक ककारस्यापि अच् प्रत्याहारे ग्रहणम् अभीष्टं नास्ति अतः चतुर्दशसूत्रीयानुबन्धेषु प्रत्याहारजन्यबोध विषयत्वाभावरूपसाध्यस्य साधनीयतया इयम् अनुमितिः अत्र पक्षतावच्छेदकावच्छेदेन अनुमितिः चिकीर्षिता एवञ्च पक्षतावच्छेदकावच्छेदेन अनुमित्सायां पक्षतावच्छेदकसामानाधिकरण्येन हेतुः यदि न भवति तदा भागासिद्धिरूपः दोषः आगच्छति भागासिद्धिः भागः इत्युक्ते अवयवः पक्षे यदि हेतुः न भवति पक्षे यदि हेतुः न भवति तदा स हेतुः दुष्टः पक्षे हेतुः न वर्तते तर्हि स हेतुः दुष्टः हेत्वाभावमध्ये पक्षतावच्छेदकावच्छेदेन अनुमितो तत्र हेतुरपि तथा एव पक्षतावच्छेदकावच्छेदेन हेतुः अपेक्षते नूनम् अपेक्षते यदि सर्वेषु पक्षेषु हेतुः न स्यात् तर्हि भागासिद्धिनामकः हेत्वाभासः आमाम् पश्यन्तु घटः अनित्यः कार्यत्वात् अत्र कार्यत्वरूपहेतुः सर्वेषु घटेषु अपेक्षते न वा आमाम् अस्ति न वा अस्ति अस्ति यदि एकस्मिन् अपि घटे कार्यत्वरूपहेतुः न स्यात् तर्हि भागासिद्धिः अतः तेन अनित्यत्वसाध्यकानुमितिः कर्तुं न शक्यते अतः अत्रापि सर्वेषु अनुबन्धेषु प्रत्याहारजन्यबोधविषयत्वाभावः साधनीयः अस्ति एवं नास्ति एकस्य अनुबन्धस्य प्रत्याहारे ग्रहणं न भवति अपरस्य अनुबन्धस्य प्रत्याहारे ग्रहणं भवति इति तु न अतः अनुबन्धत्वसामानाधिकरण्येन अत्र अनुमितेः अनभीष्टतया अनुबन्धत्वावच्छेदेनैव अनुमितेः अभीष्टतया यदि अनुबन्धत्वावच्छेदेन लोपशास्त्रीय उद्देश्यतावच्छेदकाक्रान्तत्वरूपहेतुः न स्यात् तर्हि भागासिद्धिरूपः दोषः स्यात् एवञ्च पक्षतावच्छेदकावच्छेदेन अनुमित्सायां सर्वेषु पक्षेषु हेतुमत्ता ज्ञानम् अपेक्षते यदि नास्ति तर्हि हेतोः अव्यापकत्वात् भागासिद्धिरूपः हेत्वाभासः भवति अधुना स एव दोषः अत्र पश्यति अच् स एव दोषः अत्र भवति अच् प्रत्याहारस्य सिद्धेः प्राक् हल प्रत्याहारसिद्धेः प्राक् अच् प्रत्याहारस्य सिद्धिः नास्ति अच् प्रत्याहारस्य सिद्ध्यभावे उपदेशे जनुनासिक इति सूत्रस्य वाक्यार्थबोधः न जातः न जातश्चेत् लणसूत्रघटककारस्य इत्संज्ञा न भविष्यति इत्संज्ञकत्वाभावे तस्य लोपः इत्येतत् शास्त्रीयोद्देश्यतावच्छेदकाक्रान्तत्वं नास्ति एवञ्च लणसूत्रघटक अकारे अच् प्रत्याहारस्य सिद्धेः प्राक् तस्य लोपः इति शास्त्रस्य प्रवृत्त्यभावात् तस्य लोपः इत्येतत् शास्त्रीयोद्देश्यतावच्छेदकाक्रान्तत्वं नास्ति किन्तु इत्संज्ञायोग्यत्वरूपानुबन्धत्वम् अस्ति एवञ्च पक्षतावच्छेदकम् अस्ति हेतुः न वर्तते एवञ्च पक्षतावच्छेदकाधिकरणनिरूपितभृतित्वाभावः हेतौ आगच्छति इति कृत्वा पक्षतावच्छेदकापेक्षया हेतोः अव्यापकत्वात् अत्र भागासिद्धिरूपः दोषः स्यात् एवञ्च लोपश्च बलवत्तरः इत्यस्य भाष्योक्तस्य तृतीयस्य हेतोः हेत्वाभासत्वात् अनेन हेतुना
अनुबंधेषु प्रत्याहारजन्य बोध विषयत्वाभावः साधयितुं न शक्यते। अतः लणसूत्र घटकाकारस्य अनुनासिकत्वं अप्रामाणिकमेव इति नागेशभट्टस्य आशयः। इतोपि विचाराः सन्ति, कदाचित् अवसरः लप्स्यते चेत् नूनं भवद्भ्यः निवेदयिष्यामि। छात्राणां अन्यत्रापि कक्षा भवति, अधुना कालः मन्यहम् अधिकः यापितः, अतः अत्रैव अहं पाठं समापयामि। नत्वा फणीशं नागेशस्तनुते अर्थप्रकाशकं मनोरमो मार्धदेहं लघुशब्देन्दुशेखरम्। श्री गुरुभ्यो नमः। नमांसि महोदय। हाँ प्रणाम प्रणाम। प्रश्न अस्ति नास्ति अद्य? हाँ अस्तु, तर्हि प्रणाम। ॐ यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्यास्वरूपान्तां सारदां प्रणमामि।